सदा सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्दा गोविन्द गोपिकाजीवनस्मरणम् गोविन्दा गोविन्द गो गो एवम् चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलम् वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते ते गुल्फद्वयम् खलु महातलमद्भुतात्मन् जङ्घेतलातलमथो सुतलम् च जानू किञ्चोरुभागयुगलम् वितलातले द्वे क्षोणीतलम् जघनमम्बरमङ्गनाभेर् वक्षश्च शक्रनिलयस्तव चक्रपाणे। ग्रीवामहस्तव मुखम् च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवम् जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलम् द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे च कटाक्षमोक्षः कर्णौ दिशोऽष्वियुगलम् तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च रदना शमनश्च दंष्टा मायाविलासहसितम् श्वसितम् समीरो जिह्वाजलम् वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्नेर्देवा भुजास्तनयुगम् तव धर्म देवव पृष्ठम् त्वधर्म इह देव मनः औयत्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेपः प्रजापतिरसौ वृषणौ च मित्रव श्रोणीस्थलम् मृगगणाः पदयोर्नखास्ते हस्त्युष्टसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनम् वदनाब्ज बाहु चारूरुयुग्मचरणम् करणाम्बुधेते संसारचक्रमयि वीर्यं वीर्यम् महासुरगणोऽस्थिकुला निशैलाः नाड्यः सरित्समुदयस्तरवश्च रोमा जीयादिदं वपुरनिर्वचनीयमीश हीदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे वा विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् नारायणा अखिलगुरो भगवन् नमस्ते